अतः श्रीशिवमहापुराणे षष्ट्यां षष्ट्यां कैलाससंहितायाम् अथ त्रयोविंशोऽध्यायः। सुब्रह्मण्योवाच द्वादशाहे समुत्थाय प्रातः स्नात्वा कृताह्निकः शिवभक्तान् वापि ब्रह्मणान् शिवप्रियान् निमन्त्रय तन्ममाहूय मध्याह्ने चाप्लुतान् शुभचिन् विधिवत् भोजयेद्भक्त्या स्वाध्वनिर्विविधे शुभे सन्निधौ परमेशस्य पञ्चवर्णमार्गतः पूजये तत्र संस्थाप्य प्राणानायम्यवाग्यतः महासङ्कल्पमार्गेण सङ्कल्प्यास्मद्गुरोरिह पूजां करिष्य इत्युक्त्वा ततो दर्भानुपस्पृशेत् पादौ प्रक्षाल्य चाचम्य स्वयं कर्ता च वाग्यतः स्थापयेदासने तान् वै प्राणमुखान्वस्म भूषितान् सदाशिवादिक्रमतो ध्यायेदष्टो च तत्र तान् परया सम्भवान् येत प्राणपि मुनिद्विजान् परमेष्टिगुरुं ध्यायेत् साम्बबुद्धया स्वनामतः गुरुं च परमं तस्मात् परात् परगुरुं ततः इदमासनमित्युक्त्वा चासनानि प्रकल्पयेत् प्रणवादिद्वितीयान्ते स्वस्य नाम समुच्चरन् आवहयामि नम इत्यावाह्यार्दोदकेन तु पाद्यमाचमनं चार्ध्यं वस्त्रगन्धाक्षतानपि दत्त्वा पुष्पैरलङ्कृत्य प्रणवाद्यष्टनामभिः स चतुर्थी नमोऽन्यश्च सुगन्धकुसुमेस्तथा धूपदीपो हि दत्वाच सकलाराधनं कृतम् सम्पूर्णमस्त्विति प्रोच्य नमस्कुर्यात् समुत्थितः पात्राणि कदलीपत्राण यस्तीर्याद्भिर्विशोध्य शोध्य च क्षुधान पायसापूप सुव्यञ्जनपूर्वकम् दत्त्वा पदार्थान् कदलीनालिकेरगुङ्गान्वितान् पत्रासनानि च पृथग् ध्यात सम्प्रोच्य च क्रमात् परिशिष्य च सम्प्रोक्ष्य विष्णुहव्यामिति ब्रुवन् रक्षस्वेति करस्पर्शम् कारयित्वा समुत्थितः आपोषणं समर्प्याथ प्रार्थयेतानिदं प्रति सदाशिवादया प्रीतौ वरदाश्च भवन्तु मे ये देवा इति च ततो जप्त्वेदं राक्षतं त्यजेत् नमस्कृत्य समुत्थाय सर्वत्रामृतस्मस्त्विति उक्त्वा प्रसाद्य च जपन् गणानां त्वेतयुक्रमात् वेदादीन रुद्रचम्मको रुद्रसुक्तं च पञ्च च विप्राणां भोजनान्ते तु
यावन्मन्त्राश्च साक्षतान् दत्वोत्तरापोषणं च हस्ताङ्घ्रि हस्ताङ्घ्रिमुखशोधनम् कृत्वा चान्तान् स्वासनेषु स्थापयित्वा यथामुखम् यथा सुखम् शुद्धोदकम् प्रदायाथ कुर्परादि यथोदितम् मुखवासं दक्षिणा च पादुकासनपात्रकम् व्याजनं फलकं दण्डम् वेणवं च प्रदायताम् प्रदक्षिणानमस्कारे सन्तोषाशीषमावहे पुनः प्रणम्य सम्प्रार्थ्य कुरु भक्तिमचञ्चलाम् सदाशिवादया प्रीत गच्छन्तु च यथा सुखम् इत्युद्वास्य द्वारदेशावधि सम्यगनुव्रजन् निरतस्ते निरुधस्ते परावृत्य द्वास्ते विप्रेश्च बन्धुभिः दीनानाथैश्च सहितो भुक्त्वा तिष्ठेद्यथा सुखम् विकृतं न भवेत् कापि सत्यं सत्यं पुनः पुनः प्रत्यब्धमेवं कुर्वाणो गुरुवाराधनमुत्तमम् इह भुक्त्वा महाभोगान् शिवलोकमवाप्नुयात् सुत उवाच एवं कृतानुग्रहमात्मशिष्यम् श्रीवामदेवं मुनिवर्यमुक्त्वा प्रसन्नधीर्घानिवरो महात्मा कृत्वा परानुग्रहमाशु देवः यनेमिषारण्यमुनिश्रवणानाम् प्रोक्तं पुरव्यासमुनिश्रवेरेण तस्मादस्तावधिगुरु भगवांस्तु द्वितीया आर्यो भुवने प्रास्थितः श्रुत्वा मुनीन्द्रो भवतो मुखाब्जात्सान कुमारः शिवभक्तिपूर्णः व्यासाय भक्तः स च शैववर्यः शुकाय भक्तः भविता च पूर्णः प्रत्येकमुनिशार्दूलम् शिष्यवर्गचतुष्टयम् वेदध्यायन्न संव्रतम् धर्मस्थापनपूर्वकम् वेशं पायण एव स्यात्पैलो जैमिनेरेव च सुमन्तुष्टेति चत्वारो व्यासशिष्यमहोजसः आगस्त्यश्च पुलस्त्यश्च पुलः क्रतुरेव च तव शिष्या महात्मानो वामदेव महामुने सङ्कश्च सनन्दश्च सनातनमुनिस्ततः सनत्सुजात इत्येते योगिवर्य शिवप्रिय सनत्कुमारशिष्यास्ते सर्ववेदार्थवित्तमः गुरुश्च परमश्चैव परात्परगुरुस्ततः परमेष्टिगुरुश्चैते पूज्यः स्युः शुकयोगिनः इदं प्रणस्वविज्ञानम् सितं वर्गचतुष्टये सर्वोत्कृष्टानिदानां च काश्यां सन्मुक्तिकारणम् एतन्मन्
डलमद्भूतम् एतमण्डलमद्भूतम् परशिवाधिष्ठानरूपं सदा वेदान्तारविचारपूर्णमतिभिः पूज्यं यतीन्द्रे परम् वेदादिप्रविभागकल्पित महाकाशादिनाप्यव्रतम् त्वत् त्वत्सन्तोषकरं तथास्तु जगतां श्रेयस्करं श्रीप्रदम् इदं रहस्यं परं शिवोदितं वेदान्तसिद्धान्तविनिश्रितं परम् मदः श्रुतं यद्भवता ततो मुने भवन्मतं प्राज्ञतमां वदन्ति तस्मान्नेनैव पठागतः शिवं शिवोऽहमस्मीति शिवो भवेद्यति पितामहादिप्रविभागमुक्तये नद्यो यथा सिन्धुमिमः प्रयान्ति श्रीसूत उवाच एवं मुनीश्वरा येतदुपदिश्य सुरेश्वरः संस्मृत्य चरणान् भोजे पितृसर्वसुरार्चिते कैलासशिखरं प्राप्य कुमारः शिखराव्रतम् राजितं परमाश्चर्यम् दिव्यज्ञानप्रदो गुरु वामदेवोऽपि सशिष्ये सम्प्रतः शिखिवाहनम् सम्प्रणम्य जगामाशु कैलासं परमाद्भुतम् गत्वा कैलासशिखरम् प्राप्य शनिकटं मुने ददर्श मोक्षदं मायाना सञ्चरणमिष्मीशयो भक्तया चार्पितः सर्वाङ्गो विस्मृत्य स्वकलेवरम् पपात सन्निधौ भूयो भूयो नत्वा समुत्थितः तत ततो तत, ततो बहुविधे स्तोत्रे वेदागमरसोत्कते तुष्टाव परमेशानां साम्बिकं ससुतं मुनिः निधाय चरणाम्भोजं देवदेव्यो समूर्धनि पूर्णानुग्रहमासाद्य तत्रैव न्यवसत् सुखम् भवन्तोऽपि विधितेवम् भवन्तोऽपि विधिद्वेवम् प्रणवार्थं महेश्वरम् वेदगुह्यं च सर्वस्वं तारकं ब्रह्ममुक्तिदम् अत्रैव सुखमासीनः शिवश्रेश्वरपादयो सायुज्यरूपमातुलां भजध्वं मुक्तिमूर्तमाम् अहं गुरुपदाम्भोज सेवाये बादराश्रमम् गमिष्ये भवतां भूयः सत्सम्भाषणमस्तु मे इति श्रीशिवमहापुराणे षष्ठ्यां कैलाससंहितायां द्वादशाः कृत्या वर्णन पूर्वकव्यासादिशिष्यावर्ण कथनं नाम त्रयोविंशोऽध्यायः समाप्तेयं षष्ठी कैलाससंहिता।